चूडामणिकृतविधुर्वलैकृतवासुकीः भवो भवतु भव्याय लीलाताण्डवपण्डितः। जनार्दन सुवेदी केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्री रघुनाथकीर्तिपरिसरस्य दर्शनविभागस्य सहायकाचार्यः। सामान्यतया तर्कसङ्ग्रहानुसारं यथार्थानुभवलक्षणं वर्णयितुम् उपक्रमे वैशेषिकदर्शनानुसारं सप्तपदार्थाः स्वीक्रियन्ते। तेषु अन्यतमपदार्थः भवति गुणः। गुणाश्च 24 स्वीकृता वर्तन्ते। तत्र 24 गुणेषु अन्यतमः गुणः भवति बुद्धिः इति। बुद्धेर्लक्षणं सर्वव्यवहारहेतुर्गुणो बुद्धिर्ज्ञानमिति सामान्यतया तर्कसङ्ग्रहे प्रतिपादितं। सा च बुद्धिः द्विधा विभज्यते, स्मृतिः अनुभवश्च। अत्र किञ्चित् ध्यातव्यं, साक्षात् यत् ज्ञानं भवति अर्थात् अस्माकम् इन्द्रियार्थसन्निकर्षः जातः, तदुत्तरम् अयं घटः इदं रजतं यत् ज्ञानं भवति तच्च ज्ञानम् अनुभवः इति उच्यते। अयं च अनुभवः क्षणद्वयावस्थायि, तृतीयक्षणे च विनश्यति। अर्थात् सर्वमपि ज्ञानं सामान्यतया क्षणद्वयावस्थायि एव भवति, तृतीयक्षणे विनश्यति इति न्यायवैशेषिकदर्शनयोः सिद्धान्तः वर्तते। तर्हि जिज्ञासा जायते, इदं ज्ञानं जातं पुनः तृतीयक्षणे विनष्टम्, अनन्तरं तस्य स्मरणं कथं भवति इत्यत्र आत्मनि कश्चन संस्कारः कल्प्यते। अर्थात् इन्द्रियार्थसन्निकर्षद्वारा इदं रजतम् इति ज्ञानं जातं, इदं च अनुभवात्मकं ज्ञानम् आत्मनि समानविषयकं संस्कारं जनयति। स च संस्कारः अग्रे उद्बोधकसमवधाने सति स्मृतिं जनयति। उद्बुद्धः संस्कारः एव स्मृतिं जनयति इति काचन प्रक्रिया वर्तते। आदौ सा प्रक्रिया अवगन्तव्या। अतएव स्मृतेर्लक्षणमुक्तं संस्कारमात्रजन्यं ज्ञानं स्मृतिः। अर्थात् अनुभववशात् आत्मनि संस्कारः जायते, तेन संस्कारेण जायमानं यत् ज्ञानं भवति तच्च ज्ञानं स्मृतिः इति उच्यते। तत्रापि प्रतिभिज्ञायाम् अतिव्याप्तिवारणाय मात्रपदं प्रदीयते, तस्यापि इन्द्रियार्थसन्निकर्षाजन्यत्वं एतादृशः अर्थः क्रियते। स्मृतिर्लक्षणकरणानन्तरम् अनुभवलक्षणं क्रियते, तद्भिन्नं ज्ञानम् अनुभवः इति। ज्ञानं द्विविधं, स्मृतिः अनुभवश्च। संस्कारजन्यं सर्वमपि ज्ञानं स्मृत्यात्मकं स्मृतिः इति उच्यते। स्मृतिभिन्नम् अर्थात् संस्कारजन्यज्ञानभिन्नं सर्वमपि ज्ञानम् अनुभवः इति उच्यते। स च अनुभवः द्विविधः, यथार्थः अयथार्थश्च इति। अत्र किं नाम यथार्थानुभवः इति चेत् उच्यते, तद्वति तत्प्रकारको अनुभवो यथार्थः। तद्वति इत्यत्र सप्तम्याः विशेष्यत्वमर्थः। तथा च यथार्थानुभवस्य लक्षणम् एवं भवति, तद्वत् विशेष्यकत्वे सति तत्प्रकारकत्वे सति अनुभवत्वं यथार्थानुभवस्य लक्षणम्। अस्य लक्षणस्य लक्ष्यं भवति रजते इदं रजतम् इति ज्ञानम्। अर्थात् रजतं दृष्ट्वा यदि अस्माकम् इदं रजतम् इति ज्ञानं जायते, तर्हि इदं ज्ञानं यथार्थानुभवः इति उच्यते। अस्मिन् ज्ञाने इदं लक्षणं सङ्गमनीयम्। लक्षणे दलत्रयं वर्तते। तद्वद् विशेष्यकत्वम् एकम् आदिमं दलं, तत्प्रकारकत्वं द्वितीयं, पुनः चरमं दलं भवति अनुभवत्वमिति। रजतं दृष्ट्वा इदं रजतम् इति यत् ज्ञानं जायते, इदं च ज्ञानम् अनुभवः वर्तते, तस्मात् तत्र अनुभवत्वं वर्तते। एवम् अत्र इदमपि अवगन्तव्यं भवति, अस्माकं किमपि ज्ञानं भवति चेत् तस्मिन् ज्ञाने कश्चन प्रकारः भवति, किञ्चित् विशेष्यं भवति। उदाहरणार्थं रजते इदं रजतम् इति ज्ञानं यदा जायते, तदानीं रजतत्वं प्रकारः, रजतञ्च विशेष्यम्। अर्थात् यत् ज्ञानं जायते तस्मिन् ज्ञाने, अर्थात् रजतज्ञानं जायते, यस्य ज्ञानं जायते
तत्र वर्तमानः धर्मः प्रकारः इति उच्यते। उदाहरणार्थं रजतम् अर्थात् रजतस्य ज्ञानं जातं चेत् रजते विद्यमानः धर्मः रजतत्वं प्रकारः। पुनः यद् वस्तु वर्तते तद् वस्तु विशेष्यं भवति। उदाहरणार्थं सुक्तौ इदं रजतम् इति ज्ञानं जातं, ज्ञानस्य स्वरूपं तु इदं रजतम् इत्येवम्, अर्थात् रजतस्य ज्ञानं जातं, तत्र वर्तमानः धर्मः रजतत्वं प्रकारः। पुनः यद् वस्तु विद्यते अत्र तु सुक्ति विद्यते, अतः सुक्तिविशेष्यः इति उच्यते। यत्किमपि ज्ञानं भवति, यस्य ज्ञानं भवति तत्र विद्यमानः धर्मः प्रकारः, यद् वस्तु विद्यमानं भवति तद् वस्तु विशेष्यम् इति उच्यते। रजते इदं रजतम् इति ज्ञानं यदा जायते तदानीं रजतं विशेष्यं रजतत्वं प्रकारः इति इदं रजतम् इति ज्ञाने। तथा च अत्र अस्मिन् लक्षणे तद्वद्विशेष्यकत्वे सति तत्प्रकारकत्वे सति अनुभवत्वम् इत्यत्र तत्पदेन रजतत्वं ग्राह्यं, तत्पदेन प्रकारीभूतो धर्मो धर्तव्यः। अर्थात् यतोहि अग्रे तत्प्रकारकत्वम् इति प्रदत्तं वर्तते, तत्र कर्मधारयसमासः वर्तते, स चासौ प्रकारः तत्प्रकारः इति। अर्थात् तत्पदेन यदि प्रकारः न स्वीक्रियते तर्हि तत्प्रकार इति अग्रे पदमेव न सम्पद्यते, तस्मात् तत्पदेन प्रकारीभूतः धर्मः धर्तव्यः। तथा च रजते इदं रजतम् इति ज्ञाने रजतत्वं प्रकारः, तत्पदेन रजतत्वमेव गृह्यते, तद्वत् रजतत्ववत् भवति रजतं, तच्च रजतं विशेष्यं वर्तते, अतः रजतत्ववत् रजतविशेष्यकं भवति अनुभवात्मकं ज्ञानं। रजतत्ववत् रजतविशेष्यकत्वं रजते इदं रजतम् इति अनुभवे वर्तते। तथैव तत्प्रकारकत्वं रजतत्वप्रकारकत्वं, प्रकारकत्वम् इत्यस्यापि अर्थः भवति प्रकारता निरूपकत्वं, प्रकारतायाः निरूपकं भवति ज्ञानम्। अतः रजतत्वं प्रकारः वर्तते, तादृशप्रकारता निरूपकत्वं ज्ञाने वर्तते, तस्मात् तत्प्रकारकत्वम् इदं द्वितीयमपि दलं रजते इदं रजतम् इति अनुभवे वर्तते। तथैव अनुभवत्वं तु अस्ति एव, आदौ एव प्रतिपादितं। तद्वद्विशेष्यकत्वे सति तत्प्रकारकत्वे सति अनुभवत्वम्, एतत् सम्पूर्णमपि लक्षणं रजते इदं रजतम् इति अनुभवे वर्तते, तस्मात् अत्र लक्षणसमन्वयः भवति। इदानीं प्रत्येकं पदस्य दलकृत्यं क्रियते। आदौ यदि तद्वद्विशेष्यकत्वम् इति विशेषणदलं नोपादीयते, केवलं तत्प्रकारकत्वे सति अनुभवत्वम् इत्येवम् उच्यते, तर्हि सुक्तौ इदं रजतम् इति भ्रमात्मके अयथार्थानुभवे अतिव्याप्तिः भवति। यतोहि सुक्तौ इदं रजतम् इत्यनुभवेपि रजतत्वं प्रकारः भवति, अतः तत्पदेन रजतत्वं स्वीक्रियते, रजतत्वप्रकारकत्वम् अनुभवत्वम्, एतद् दलद्वयमपि तत्रैव वर्तते। सुक्तौ इदं रजतम् इति भ्रमे, अतः तत्र अतिव्याप्तिः भवति। तत्र अतिव्याप्तिवारणाय तद्वद्विशेष्यकत्वम् इति दलं देयम्। तद्वद्विशेष्यकत्वदल उपादाने च तत्र अतिव्याप्तिर्न भवति, यतोहि तत्पदेन रजतत्वं स्वीक्रियते, रजतत्ववत् रजतं भवति, रजतं च सुक्तौ इदं रजतम् इति ज्ञाने विशेष्यं नास्ति, सुक्तौ इदं रजतम् इति ज्ञाने तु सुक्तिरेव विशेष्या वर्तते। अतः रजतत्ववत् रजतविशेष्यकत्वाभावात् सुक्तौ इदं रजतम् इति भ्रमात्मके ज्ञाने अतिव्याप्तिः न भवति, तस्मात् प्रथमं दलं सार्थकम्। इदानीं तद्वद्विशेष्यकत्वम् इति दलं नोपादीयते, तत्प्रकारकत्वम् इति दलं नोपादीयते, तद्वद्विशेष्यकत्वे सति अनुभवत्वम् इत्येवम् उच्यतां। किमर्थं तत्प्रकारकत्वम् इति दलम् इति प्रश्ने सति अत्र उच्यते पुनरपि सुक्तौ इदं रजतम् इति भ्रमे अतिव्याप्तिः भवति, यतोहि यदा तत्प्रकारकत्वम् इति दलं नोपादीयते तदानीं तत्पदेन प्रकारीभूतो धर्मो धर्तव्यः इति नियमः न भवति। अतः अस्माभिः तत्पदेन सुक्तित्वं स्वीक्रियते। ज्ञानं वर्तते सुक्तौ इदं रजतमिति, अत्र तत्पदेन अस्माभिः रजतत्वं न स्वीक्रियते, अपि तु सुक्तित्वमेव स्वीक्रियते। सुक्तित्ववत्
सुक्तिविशेष्यकत्वं सुक्तौ इदं रजतमिति भ्रमे अस्ति पुनः अनुभवत्वमपि अस्ति इति कृत्वा पुनरपि अस्मिन् भ्रमे अतिव्याप्तिः भवति। अतः तत्र अतिव्याप्तिवारणाय तत्प्रकारकत्वम् इति दलं देयम्। तत्प्रकारकत्वदल उपादाने स एकत्र उपात्तयोः तत्पदयोः समानार्थकत्वम् इति नियमेन यदि तत्पदेन सुक्तित्वं स्वीक्रियते चेत् अग्रेपि तत्पदेन सुक्तित्वमेव ग्राह्यं। तथा च सुक्तौ इदं रजतमिति भ्रमात्मके ज्ञाने सुक्तित्वप्रकारकत्वं नास्ति, अतः तत्र अतिव्याप्तिः न भवति। यदि तत्पदेन रजतत्वं स्वीक्रियते तर्हि रजतत्वप्रकारकत्वं सुक्तौ इदं रजतमिति भ्रमे गच्छति चेदपि रजतत्ववत् रजतविशेष्यकत्वं तत्र न गच्छति, अतः नातिव्याप्तिः। अतः दलद्वयमपि सार्थकम्। इदानीम् अनुभवत्वम् इति पदं त्यजामः। अन्तिमं दलं लक्षणं भवति तद्वद्विशेष्यकत्वे सति तत्प्रकारकत्वम्। अनुभवे यः प्रकारः भवति यच्च विशेष्यं भवति तदेव तज्जन्यसंस्कारे संस्कारजन्यस्मृतौ च भवति। अर्थात् तेन ज्ञानेन तत्प्रकारकः तद्विशेष्यकसंस्कारः एव जन्यते, पुनश्च तेन संस्कारेण तत्प्रकारक तद्विशेष्यकस्मृतिः जन्यते। अर्थात् यद् विषयकः अनुभवः तद्विषयकः संस्कारः तद्विषयकः एव स्मृतिर्भवति। तथा च यथार्थ अनुभवजन्य यः संस्कारः भवति तत्र अथवा यथार्थ अनुभवजन्या या स्मृतिर्भवति यथार्थस्मृति तत्र तद्वद्विशेष्यकत्वमपि भवति तत्प्रकारकत्वमपि भवति। तत्र अतिव्याप्तिवारणाय इदम् अनुभवत्वपदं दलं देयमेव। तथा च सम्पूर्णं लक्षणं भवति तद्वद्विशेष्यकत्वे सति तत्प्रकारकत्वे सति अनुभवत्वं यथार्थानुभवस्य लक्षणम्। अस्मिन् लक्षणे पुनः समूहालम्बनात्मके भ्रमे अतिव्याप्तिः भवति। यथा उदाहरणार्थं रङ्गरजतयोः इमे रजतरङ्गे, रङ्गांसे रजतत्वस्य भ्रमः रजतांसे रङ्गत्वस्य भ्रमः। अत्र इदमेकं समूहालम्बनात्मकं ज्ञानं वर्तते। समूहालम्बनं नाम नानामुख्यविशेष्यताशाली ज्ञानम्। अर्थात् यस्मिन् ज्ञाने अनेकं मुख्यविशेष्यं भवति चेत् तत् ज्ञानं समूहालम्बनात्मकं ज्ञानम् इति उच्यते। अत्र च रङ्ग इति एकं विशेष्यं रजतम् इति अपरं विशेष्यम् इति कृत्वा इदं ज्ञानं समूहालम्बनात्मकम् इति। तथा च रङ्गरजतयोः इमे रजतरङ्गे इत्यत्र रजतत्वमपि प्रकारः रङ्गत्वमपि प्रकारः, रजतमपि विशेष्यं रङ्गमपि विशेष्यं। तथा च रजतत्ववत् रजतविशेष्यकत्वमपि अस्ति रजतत्वप्रकारकत्वमपि अस्ति इति कृत्वा अस्मिन् भ्रमे अतिव्याप्तिः भवति यथार्थानुभवलक्षणस्य। तत्र अतिव्याप्तिवारणाय तद्वन्निष्ठविशेष्यतानिरूपित तन्निष्ठप्रकारताशाली अनुभवत्वम् इति लक्षणस्य परिष्कारः क्रियते। एवं कृते सति वस्तुतः अत्र किं भवति, रङ्गांसे रजतत्वं भासते रजतांसे रङ्गत्वं भासते। अतः इदम् अयथार्थानुभवात्मकं ज्ञानम् इति उच्यते। अत्र च तत्पदेन यदि रजतत्वं स्वीक्रियते रजतत्ववत् रजतनिष्ठविशेष्यता तु अस्ति, रजतत्ववत् रजतनिष्ठविशेष्यतानिरूपित रजतत्वनिष्ठप्रकारता नास्ति। यतोहि रजतत्वं तु रङ्गांसे भासते। एवमेव तत्पदेन यदि रङ्गत्वं स्वीक्रियते रङ्गत्ववत् रङ्गं विशेष्यं वर्तते, रङ्गत्ववत् रङ्गनिष्ठविशेष्यता वर्तते, पुनः रङ्गत्वनिष्ठप्रकारतापि वर्तते, परन्तु रङ्गत्ववत् रङ्गनिष्ठविशेष्यता निरूपिता रङ्गत्वनिष्ठप्रकारता नास्ति। अतः तद्वन्निष्ठविशेष्यता निरूपित तन्निष्ठप्रकारताशाल्यनुभवत्वम् अस्मिन् समूहालम्बनात्मके अयथार्थानुभवे नास्ति इति कृत्वा अत्र अतिव्याप्तिः न भवति। एतावदेव उक्त्वा विरम्यते। जयतु संस्कृतं, जयतु भारतम्।